प्रार्थनया वयं वर्गस्य प्रारम्भं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसारपरमाम् आद्या जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिः प्रदां शारदाम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेषाम् आगतानां स्वागतम्। सम्प्रति तिङन्तानाम् उपसिद्धि इति विषयं स्वीकृत्य अस्माकम् अध्ययनं प्रचलन् अस्ति। गतवर्गे वयं गणानां विषये गणानां विकरणानां प्रत्यये किञ्चित् पठितवन्तः। सार्वधातुकलकाराः सार्वधातुकप्रत्यया च पुनश्च आर्धधातुकप्रत्ययः आर्धधातुकलकारा च तेषां विषये किञ्चित् ज्ञानं लब्धम्। तर्हि अद्यतनवर्गस्य प्रारम्भं यदा करोमि तस्मात् पूर्वं किञ्चित् प्रष्टुमिच्छामि, मनसि अस्ति न वा इति। सुजाता महोदय, सर्वे जनाः ये शक्यन्ते वीडियो उद्घाटयन्तु कृपया। अस्तु, गणानां नामानि वदतु कृपया सुजाता भगिनी। कति गणाः सन्ति? दशगणाः सन्ति। नामानि कृपया। भवादि, अदादि, जुवादि, दिवादि, स्वादि, तुदादि, रुदादि, तनादि, क्रादि और चुरादि। उत्तमम् उत्तमं, धन्यवादः भगिनी। मैथिली भगिनीं पृच्छामि वा? शक्नोमि महोदय, विस्मृतवती वा या स्मरन् अस्ति वा? पुनः एकवारं वदतु, गणानां नामानि वदतु। ओके, भवात्याधादि न इदानीं कारिका न, नामानि वदतु। नामानि भवादिः, अदादिः, दुदादिः। कारिका मनसि अस्ति चेत् सम्यक् रीत्या आगच्छति। भवाद्यादादि रुदाद्यादि, रुदादिः, नो, जुहोत्यादिः, थर्ड वन, जुहोत्यादिः, दिवादिः, then after दिवादिः स्वादिः, उत्तमं, then दुधादिः, तुदादिः, then रुदादिः, तनु तनादिः, तनादिः, ओह तनु is okay, तनादिः, then क्रियादिः, क्रयादिभिः, क्रयादिः, ओके, क्रयादि, चुरादिः। उत्तमं। सत्या भगिनी, एतेषां विकरणं वदतु कृपया। विकरणानाः भवादिगणस्य शप् इति विकरणं केन सूत्रेण शपः विधानं भवति? लशक् वदति। शपः केन सूत्रेण विधानं भवति?
किंगशिप सर किस सूत्र से शब का विधान किया है कि भाई भवादि के साथ में यही लगेगा, वो कौन सा सूत्र है? न जानामि महोदय। हाँ, कर्तरी शब। कर्तरी शप् कर्तरी शप् हाँ अदादिगणस्य शप् शप्लुक् शब्लुक् उत्तमम्। शप्लुक् अदादि जुहोत्यादि आगमिष्यामि हाँ, जुहोत्यादि शप् श्लु शब श्लु उत्तमम्। दिवादिश्च श्यन् दिवादिभ्यः शन उत्तमम्। स्वादि श्नु स्वादिष्णु स्वादिभ्यः श्नुः श्नु उत्तमम्। तदादिश्च तुदादिभ्यः तुदादिगणस्य शु शः शः रुदादि श्न हाँ, श्नम् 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 श्नम्। श्नम् श्नम् तनादि उ तनादिभ्यः उ उः उः तनादिभ्यः उः उः क्रियादिश्य श्ना श्ना and चुरादिश्य शप् चुरादिभ्यः निच अधिकम शप् निच प्लस शप अधिकम निच शप् प्लस शप चुर बोलते हैं ना, क्या चीज? चुर। चुरादि गण का विकर्ण कौन सा है, हम वो पूछ रहे हैं। णिच और शब्द दोनों लगता है। नीच और शप, ओके। महोदय, दिस गण विकर्ण प्रत्यय इज सेम फॉर ऑल आत्मनेपदी धातु एंड परस्मैपदी धातु। सार्वधातुका लकाराः ये सन्ति लट् लोट् लङ् विधिलिङ्, एतेषां वयं यदा तिङन्तानां प्रक्रियां कुर्मः कर्तृ-अर्थे तर्हि गणविकरणप्रत्ययाः भवन्ति। उत्सर्गरूपेण पाणिनिना कर्तरि शप् इत्येव उक्तम्। तर्हि यस्मिन् गणे किमपि न उक्तं यत् अस्य गणस्य यद् विकरणं भवति तस्य गणस्य कृते शब् एव उत्सर्गरूपेण आगच्छति। बाय डिफॉल्ट उत्सर्ग इज इक्वल बाय डिफॉल्ट यत्र यत्र न पठितं, परन्तु अपवादाः सन्ति। यदा दिवादिभ्यः शन्, तुदादिभ्यः शः, रुधादिभ्यः श्नम्, क्रादिभ्यः श्ना, एते अपवादाः सन्ति, परन्तु उत्सर्गरूपेण कर्तरि शप् इत्यनेन शपः भवति। अस्तु। And one more doubt, Mahodaya, in all ganas that 4 rules Dhatva Deshaga 4 rules is applied for same, Mahodaya, for all ganas. हाँ, धातुभ्यः यदा वयं सोपानानि स्वीकुर्मः आदौ धातोः चयनं यदा उपदेशरूप अवस्थायाम् अस्ति धातु तर्हि तस्य इत् संज्ञा करणीया, तथा अनन्तरं 4 rules सत्वादि कार्याणि यदा लभ्यते चेत् सत्वादि कार्याणि करणीयानि। अस्तु महोदय, दट् सत्वादि कार्याणि नो नः इति सूत्रम् अस्ति खलु, that is same for all ganas, adadi and rudadi swadi all ganas, it's same. यत्र यत्र णकारः उच्यते आदौ धात्वादेः शः सः इति प्रथमं सूत्रम्, अनन्तरम् अणो नः। Okay, in previous last class video मध्ये एक संशयः अस्ति, अदादिगणस्य वा शप् इति, रुदादिगणस्य रुद् अधिकं श्नम् इति धातु अस्ति, तत्र नो नः रूपेण रुणद् इति भवति। नो नः रूपेण अनन्तरं न, अत्र श्नम् आगच्छति। नो नः तु धातुभ्यः विद्यते। ओ ओके ओके। नो नः धातुभ्यः, श्नम् इति प्रत्ययः अस्ति, शकारस्य संज्ञा जाता केन सूत्रेण? शकारस्य संज्ञा लशक्वतद्धिते। देन् मकारस्य केन सूत्रेण? हलन्त्यम्। तर्हि यदा मकार अस्ति, मकार इत्संज्ञा अस्ति, तर्हि मित् आगच्छति खलु, मित् अस्ति, मिदचोन्त्यात् परः, यदा अन्तिम अचः परे तस्य आगमः भवति अथवा तस्य स्थापनं भवति। अतः रुध इति धातु अस्ति, तत्र यदा वयं तस्य अनुपूर्वीं कुर्मः तर्हि रकार रेफ
उकार धकार हम्म। एव अवशिष्यते। तर्हि हम्म। रकार धकारयोः मध्ये रेफर धकारयोः मध्ये उकार एकमेव तस्य वोवल् अथवा स्वरः अस्ति। तस्य अनन्तरं नकारस्य आगमः आगमः न परन्तु श्नम् इति अस्ति। तस्य शकार मकारयोः इत्संज्ञा भवति, लोपो Like भवति। vandu dhatu, like vandu No, dhatu, no, no, right, no, no, Mahodaya? no, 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 no. Vand dhatu is different. It is a idito num dhatu. तस्य नुमागम Idito भवति। num dhatu. परन्तु Ah, अत्र okay. यदा मकार अस्ति, मित् अस्ति, अनेन मिदचोन्त्यात् परः इति सूत्रेण अन्तिम अचः परे भवति। रुद्ध प्लस which श्नम् न letter? भवति। Okay, Mahodaya, that Okay, nakaram, natvam nakaram. Mahodaya, if you can show it in the board, it will be Okay, easier. okay, okay, okay. I'm sharing it. अस्तु, द्रष्टुं शक्नुवन्ति वा सर्वे? आम् Mahodaya. Last 5 minutes before closing, Mahodaya, Okay. that video. I'll type. Okay. Rudh plus Rudh adhikam shnam dhatu. That is धातु rudadiganam. नास्ति, श्नम् Sorry, इति विकरणप्रत्ययः। shnam iti vikaranapratyaya. Rudh dhatu, rudadi ganam. अत्र रेफ अस्ति, उकार अस्ति, धकार अस्ति। अस्तु, तस्मात् अनन्तरं शकार अस्ति, नकार अस्ति, अकार अस्ति, मकार अस्ति। अस्तु, अत्र आदौ श्नम् इत्यस्य इत्संज्ञा कुर्वन्तु सर्वे। काभ्यां सूत्राभ्याम् इत्संज्ञा भवति? हलन्त्यम् इति सूत्रेण इत्संज्ञा, लशक्वदतिते इति सूत्रेण शकारस्य इत्संज्ञा भवति। न इति अवशिष्यते। अत्र इन् प्लस् अकारम् अस्ति। अत्र किं भवति? र उ रेफ उकार धकार, ओके, प्लस नकार, नकार तथा अकार एव अवशिष्यते। तर्हि अत्र यतोहि मित् अस्ति, तर्हि अन्तिम अचः परे भवति। अत्र रेफ तथा धकारयोः मध्ये उकार एकमेव स्वरः अस्ति खलु? महोदय, कुत्र मित् अस्ति? दट् इस् लोपः आल्रेडि महोदय। श्नम् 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 इति विकरणप्रत्ययः अस्ति, सः मित् अस्ति। मित् अस्ति, अस्तु। मित् अस्ति, अनेन मिदचोन्त्यात् परः इति सूत्रेण अन्तिम अचः परे भवति। अन्तिम अचः धातुः कुत्र अस्ति? रेफ उकार। अन्तिम एकमेव स्वरः अस्ति, अच अस्ति तत्र। तर्हि किं भवति? रेफ उकार नकार धकार इति भवति। अनेन this nakara comes in between the dhatu, Mahodaya. आम्, this vikarna pratyaya dhatu. Antim achah pare. We have to find the, yes, because shina or shnu, there is no mit or kit, right? Only in the shnam there is a mit agam, right? So he has told already where this shnam has to be placed. So now we have ru, na and dha. Now dhanatvam kicks in, then ru, na and dha. Ru, na, dha. Runat. Okay. In this we are applying no naha sutram, Mahodaya. No. No. Anatvam, anatvam. Natvam, okay. Anatvam bhavati. No naha sutram dhatau bhavati. Dhatau bhavati. Dhatau adau yadi anakara asti tasya nakara bhavati yatha णीय प्रापणे इति धातु अस्ति। णीय प्रापणे तस्य आदौ स्थित अणकारस्य नकार भवति। नी इति अवशिष्यते। परन्तु अत्र किम् अस्ति यत् विकरण प्रत्यय मित् अस्ति। अनेन धातौ यत् अन्तिम स्वरः अस्ति तस्मात् अनन्तरम् आगच्छति। ओके महोदय। देन् चिनु इति स्वादिगणस्य धातु चिनु इति ची अधिकं श्नु ची, ओके,
अत्र ची। मकारं अत्र श्नु अत्र मकार नास्ति। मकार अतः चिनु इति तदेव ची अवशिष्यते। नु शकारस्य संज्ञा भवति। अस्तु अस्तु महोदय। I have one doubt here. वदतु। Mahoday, this again, when mit dhatu is there, that what is the sutram? Dhatu is not mit. Sorry, mit Vikarana. mit vikarana hai. In that, how do we? What is the sutram, sir? Midachontyat paraha. Midaton. Whatever It is there the in the myth. Karapatram that Mahodaya had sent earlier. It's there. Midachontyat paraha antim achah pare tasya sthapanam bhavati. Okay. So all other vikranas don't have makara at the end, so they are not myth. Okay. Only this shnam has a makara, and accordingly it will be the after the antim swara. Sir, then I got that, sir. What again is that who has been taken out in the That I have done the Anupurvi to show each and every vowel and swara, varna separately. Why are we doing this? No, okay, got it, sir. Thank you. The actually dhatu is rudh, and Right, then sir. shnam. Then the nakara comes in between ru and dha. Then how it comes in between ru and dha? Yes, sir. Got it, sir. Thank you. Okay. अस्तु। क्रियादिगणस्य क्रि अधिकं श्ना इति धातु अस्ति। तर्हि तत्र मित् नास्ति, तत्रापि मित् नास्ति। क्रि नास्ति महोदय, बट् ना इति किमर्थम् आगच्छति तत्र? अणत्व भवति। कोविड् मार्गे वयं पठितवन्तः खलु अणत्वं। रसाभ्यां णोनः समानपदे। ओके अस्तु महोदय। रेफ ऋकार तथा मूर्धन्य शकार यदा एकपदे भवति तदा रेफ अथवा शकार ऋकारयोः परे आगच्छते नकारस्य अणकार भवति, मूर्धन्य भवति। आम् महोदय, अत्र अवगतम्। अस्तु, इदानीं कोऽपि प्रश्नः अस्ति वा? न महोदय। अस्तु, तर्हि वयं किञ्चित् पुनरावर्तनं कुर्मः। प्रकृतिः प्लस् प्रत्ययः इक्वल् टु पदम्। प्रकृतेः नैकाः अर्थाः भवन्ति। Just because if I take a pat dhatu, patha, I can use it in a different way, like pathati, like studies. I am studying. I want to study. I should study. Or the patha become reader or readable. Saman ritya. Pathati, apathat, pathatu, pathet, पाठः, पाठकः, एतादृशाः रूपाणि भवन्ति। मतलब इसको बोलते हैं अनंत रूप, इसको अनंत अर्थ मिलते हैं। तो ईच एंड एवरी अर्थ, प्रत्येकस्य अर्थस्य दर्शयितुं, अर्थनं दर्शयितुं वयं प्रत्ययानां प्रयोगं कुर्मः। So if I want to pathati, I will use lat lakarasya ti pratyayah. If I want to use pathatu, I want to use lot lakarasya tu pratyayah. If I want to use the pathaka, I will use patha plus anamul pratyayah. If I want to use patha, I will use patha plus ghai pratyayah. So for each meaning, I have a set of pratyaya. Okay. So now this is my vivaksha, what I want to disclose or to tell someone. Aham pathami, saha pathati, pathah asti, maya pathah pathitah. So pathyam, that this is readable, right? Pathet, pathah, pathakah, kah pathati pathakah, kartrarthe. Patha is a bhava. Bhavarthe ghai. So in the same dhatu or the prakriti, if I take, it has
infinite meanings, and for each, to denote each and every meaning, we have pratyayas. Like all dashalakara pratyayah bhavanti, tasmadanantam krut pratyayah api bhavanti. So each pratyaya denotes a different set of meaning, and that is why we are using different pratyayas. धातुभ्यः ये प्रत्ययाः विधीयन्ते ते द्विधा भवन्ति, भिद्यते, सार्वधातुक प्रत्ययः तथा आर्धधातुक प्रत्ययः। अत्र पश्यन्तु, पठ इति धातुः अस्ति, तस्मात् पठति, पठिष्यति, पठतु, अपठत्, पाठक, पाठ, पठनम् एतादृशानि रूपाणि शक्यन्ते। प्रत्येकस्य अर्थनस्य बोधनं कारयितुं भिन्नानां प्रत्ययानां प्रयोगः भवति। यत् मया उक्तं, पठ प्लस लट् पठति, पठ प्लस लोट् पठतु। यदा लोट् लट् इति मया लिखितं तर्हि लकार प्रत्ययः अस्तु। पठ प्लस लृट् पठिष्यति, पठ प्लस विधिलिङ्ग् पठेत्, पठ प्लस घञ् पाठ, पठ प्लस ऋमुल् पाठक। एतादृशाः विविधाः प्रत्ययाः सन्ति, तेषां विविधाः अर्थाः अपि सन्ति। धातुभ्यः द्विविधौ प्रत्ययौ भवतः, सार्वधातुक प्रत्ययः तथा आर्धधातुक प्रत्ययः। यदा मया निश्चितं यत् धातुभ्यः अहं सार्वधातुक प्रत्ययं योजयामि, तथा मया किं किं दर्शितव्यं, किं किं करणीयम्। तो तर्हि यदा सार्वधातुक प्रत्ययः आगच्छति, स सर्वप्रथमं पृच्छति, धातुं पृच्छति, भवतः कः गणः? आदौ सार्वधातुक कर्तृवाच्ये। तर्हि यदा भूधातु अस्ति, सः वदति अहं भवादिगणस्य धातुः अस्मि। पुनः सः सार्वधातुक प्रत्ययः पृच्छति, भवतः गणचिह्नः कः? तर्हि सः वदति मम गणचिह्नः इत्युक्ते विकरण प्रत्ययः अस्ति शप्। इदानीं सर्वत्र यदा सार्वधातुक कर्तृवाच्ये सर्वदा गणविकरणानां योजनं भवति। परन्तु यदा आर्धधातुक प्रत्ययाः सन्ति, अथवा कर्मणि अस्ति अथवा भावे अस्ति, तर्हि सार्वधातुके यक् इति किञ्चित् सूत्रमस्ति। तेन ये सार्वधातुक प्रत्ययाः सन्ति अथवा लकाराः सन्ति, तेषां स्थाने वयं गणविकरणानां योजनं न कुर्मः। केवलं यक् इति एव प्रत्ययः भवति। को धातुः कस्मिन्नपि गणे भवतु, परन्तु केवलं कर्मणि अथवा भावे यदा प्रयोगः अस्ति चेत् केवलं यक् इत्यस्य प्रयोगः भवति। सार्वधातुक लकारेषु के लकाराः सार्वधातुक लकाराः सन्ति? कार्तिक महोदय वदतु कृपया। सार्वधातुक लकाराः अनम्यूट भवन्तु। लट् लकारः, लोट्, लङ् and विधिलिङ्ग् and shit. नहीं, सार्वधातुक लकाराः। लकार shit is not a it will be कृदन्त। Yes. Okay. So चतुर्षु लकारेषु यदा हम कर्मणि अथवा भावे इति मम विवक्षा अस्ति चेत् यक् प्रत्ययस्य प्रयोगः भवति। परन्तु कर्तृर्थे अस्ति चेत् मया गणविकरण स्थापनीयम्। अस्तु, धातु प्लस गणविकरण प्रत्ययः प्लस सार्वधातुक प्रत्ययः। सार्वधातुक प्रत्ययः के सार्वधातुक प्रत्ययः वदतु। सूत्रं किम् अस्ति? What are called सार्वधातुक प्रत्ययः? दशगणानां सार्वधातुक प्रत्यय का कौन सा सूत्र बताता है? तिंशित सार्वधातुकम्। किं वदति इदं सूत्रम्? तिङ् प्रत्यय
गणस्य उकार तनुदिगण विहाय सर्वे गण प्रत्यय षित् प्रत्यय and तिङ् प्रत्यय. एते प्रत्ययः गणाः तिप्तस्जि प्रत्ययस्य च एकमेकं कृत्वा वदतु, एकमेकं कृत्वा। अहम् आहवयामि। हा, लक्ष्मी भगिनी वदतु। ये ये प्रत्ययाः शकारः तालव्यचकारः हा, तालव्यषकारः। अनन्तरं तिङ् प्रत्ययानाम् एव योजनीयम्। तिङ् प्रत्ययेषु अपि द्वौ लकारस्य प्रत्ययः, द्वौ लकारयोः प्रत्ययः आर्धधातुकसंज्ञकाः भवन्ति। कौ लकारौ तौ? लृट् and No. Vidiling, Ashiling. आशीर्लिङ्ग् and विधिलिङ्ग्. No. ना विधिलिंग सार्वधातुकम्। न, पहले आशीर्लिंग क्वेश्चन को समझिए, मैंने क्या पूछा। ये कौन दो लकार के तिंग प्रत्यय है जिसको आर्ध धातुक है? वो ट्राई एंड अंडरस्टैंड। हाँ, आप बताइए। आशीर्लिंग एंड रिंग नो लिट लिट च लिट च विधिर्लिंग नो आशीर्लिंग। क्षम्यताम् आशीर्लिंग लिट एंड आशीर्लिंग। उत्तम। अब ऐसे भूलेंगे तो कैसे चलेगा? नहीं, actually it is by slip of tongue it has come, otherwise I know it is आशीर्लिंग। ओके, उत्तमम्। तर्हि ये प्रत्ययाः सार्वधातुकाः न सन्ति, तथा आशीर्लिङ् लकारस्य तथा लिट् लकारस्य ये तिङ् प्रत्ययाः सन्ति, ते प्रत्ययाः आर्धधातुकसंज्ञकाः सन्ति। सो आर्धधातुकं शेषः इति पाणिनिना उक्तम्। ये प्रत्ययाः षित् नास्ति, ये प्रत्ययाः तिङ् अस्ति, तिङ् सन्ति, परन्तु आशीर्लिङ् नास्ति, लिट् लकारस्य नास्ति, ते प्रत्ययः सार्वधातुकः। तिङ् षित् सार्वधातुकम्। सो व्हाट he told, he given only one example, one sutra to one definition of a sarvadhatuk prakriya or sarvadhatuk pratyayas, and which is called an utsarga sutra. Utsarg is English में by default, like kartari shab is by default. यत्र यत्र न पठितं तत्र तत्र इदं सूत्रम् आगच्छति। अस्तु, इदानीं किं भवति? उत्सर्गरूपेण इदं कथितम् अस्ति। इदानीं पुनः किं वदति? आर्धधातुकं शेषः अपवादः अस्ति। ये षित् नास्ति ते आर्धधातुकसंज्ञकाः सन्ति। पुनश्च तिङ् लकारेषु अपि लिट् लकारस्य तथा आशीर्लिङ् लकारस्य प्रत्ययः तिङ् सन्ति, परन्तु आर्धधातुकसंज्ञकाः सन्ति। अवगन्तुं शक्नुवन्ति वा सर्वे? आम् महोदय। सो आर्धधातुक प्रत्यये कर्मणि भावे कर्मणि भावे इदानीम् आगच्छति, चिन्ता मा। Okay. So in the now what we are doing is the kartrarthe. So lakara has three meanings. What we have done, लह कर्मणि च भावे चा कर्मे केभ्यः, कर्तृ अर्थ में, कर्म अर्थ में और भावे अर्थ में इसका तीन प्रयोग होता है। यदा धातुः सकर्मक अस्ति तथा कर्तृ अर्थे अपि भवति, कर्मार्थे अपि भवति। धातुः अकर्मक अस्ति तर्हि धातु कर्मणि अर्थे तथा भावार्थे भवति। भाव धातु अकर्मक अस्ति तर्हि भाव अस्ति तथा भावार्थे भवति तथा कर्तृर्थे अपि भवति। यथा रामः गच्छति इति वयं सकर्मक गम धातु सकर्मक अस्ति। अनेन रामः गच्छति। कः गच्छति? अत्र कर्तुः प्रधानत्वम् अस्ति। कर्ता इज मोर इम्पोर्टेंट। बालकः खादति। कः खादति? दिस इज मोर इम्पोर्टेंट। इदानीं यदा खादति इति आगच्छति तर्हि द नेक्स्ट क्वेश्चन शुड बी
किं खादति, तस्य खादनस्य कः प्रयोजनः, किं प्रयोजनमस्ति, किं कारणात् केन कारणेन स खादति, बुभुक्षा अस्ति तेन कारणेन खादति वा स्वादः अस्ति आगच्छति मह्यं बहु रोचते अनेन खादामि। यथा मया भोजनं समाप्तं, सम्पूर्णं भोजनं समाप्तं, परन्तु यदा कोऽपि मिष्टान्नम् आगच्छति, रसगोलकम् आगच्छति, तर्हि एकद्वयम् अहं खादितुं शक्नोमि, मम उदरं सम्पूर्णम्। अस्मिन् उदरपूरणार्थे अहं न खादामि, तर्हि मम अपेक्षा उदरपूरणं नास्ति, परन्तु मम भावः अस्ति अहं खादामि। तर्हि अस्य क्रियायाः भावः द्रष्टव्यं। My vivaksha is not to eat for just because I am hungry. The hungriness is no longer together, is important now. But my bhava, that even if my stomach is full, I can have couple of rasgullas in between. रसन स्वाद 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 के कारण, मेरा भाव के कारण. So this is a bhave prayoga basically. So when I say parnam patati, कर्तृ प्रयोग पत धातु अकर्मक धातु, पर्णेन पत्यते. सो धातुः अत्र किमपि कर्म नास्ति, केवलं भावः एव दर्शति. So in three types, lakaras can be used in three types: kartri, karmani, and bhave. So when we are using in a karmani and bhave, सार्वधातुक लकारेषु यक प्रत्यय आगच्छति. कस्मिन्नपि गणे भवतु धातुः, परन्तु गण विकरण न आगच्छति, केवलं यक विकरण प्रत्यय आगच्छति. महोदय एक निमिष. In both in karmani and bhave prayogas, this yak pratyaya. Yes, karmani and bhave. एक उदाहरणं ददातु महोदय धातु. अत्र पश्यतु, अत्र धातु प्लस यक विकरण प्लस सार्वधातुक प्रत्यय कर्मणि भावे. गम धातु अस्ति, तेन सह यक प्रत्ययस्य प्रयोगं कुर्मः. ते इति आत्मनेपदी प्रत्यय यदा कर्मणि भावे अस्ति तर्हि आत्मनेपदी प्रत्ययः भवन्ति. तर्हि गम्यते इति रूपं भवति, पठ्यते इति रूपं भवति. तर्हि यकार यदि दृश्यते ते यक प्रत्ययस्य यकार. अस्तु, धातुः प्लस गण विकरण प्रत्ययः प्लस सार्वधातुक प्रत्ययः कर्तृर्थे आगच्छति. यदा कर्तृवाच्य अस्ति तदैव गण विकरण प्रत्ययः आगच्छति सार्वधातुक लकारेषु. So as and when we are adding, we have to first decide whether I want to put it in a kartari arthe or karmani or bhave. Once I decided that, and I have put the sarvadhatuk pratyaya. So as soon as the sarvadhatuk ting pratyaya comes or shit pratyaya comes, it will ask, Bhavan kasmin gane vidyamanah asti. तर्हि धातुः वदति, हम इदं गणे एव अस्मिन् गणे अस्मि, दिवादिगणे अपि भवितुम् अर्हति, चुरादिगणे अपि अस्मि अथवा भ्वादिगणे अस्ति. तथा पुनः प्रश्नं करोति यत् भवतः गणचिह्नः कः. तर्हि पुनः सा वदति, यतोहि अहं भवादिगणे अस्मि, मम गणचिह्नं शप् इति. अहं दिवादिगणे अस्मि, मम गणचिह्नम् अस्ति शन्. तुदादिगणे अस्ति चेत् गणविकरणः श इति. इदानीम् इति आवश्यकं. यदा चतुर्णां लकाराणां प्रयोगं कुर्मः कर्तृर्थे, तदा सर्वदा गणविकरणानां प्रयोगः भवति एव, अन्य कोऽपि उपायः नास्ति. परन्तु यदा वयम् आर्धधातुकलकाराणां प्रयोगं कुर्मः तर्हि गणविकरणानां प्रयोगः नास्ति. यतोहि लकारप्रत्ययः लकारविकरणप्रत्ययः आगच्छति. यदा
लृट् लकार अस्ति तर्हि स्य इति लकार विकरण प्रत्ययः अस्ति। लुट् लकारस्य तास् इति प्रत्ययः अस्ति। लुङ् लकारस्य चिलि प्रत्ययः अस्ति। आशीर्लिङ् लकारस्य कोऽपि प्रत्ययः नास्ति। अस्तु, अत्र मया अत्र दर्शितमस्ति भू प्लस शप् प्लस् यदा धातु भवादिगणे अस्ति तर्हि शप् इति उत्सर्ग औत्सर्गिकरूपेण आगच्छति कर्तरि शप् इत्यनेन। अनेन मया उत्सर्गः इति लिखितम्। तेन विहाय ये अन्ये प्रत्ययाः अन्ये गणाः सन्ति चुरादिगण अपि विहाय करो यतोहि चुरादिगणस्य कृते अपि कोऽपि कर्तृवाच्ये किमपि न लिखितं, यतोहि औत्सर्गरूपेण शपः विधानं भवति। अत्र दिव् धातु अस्ति, दिवादिगणस्य धातु, तेन सह षन् विकरण प्रत्ययः आगच्छति, दीव्यति इति रूपं भवति। दीर्घ हाँ, दीर्घ भवति। हलिच इति सूत्रमस्ति, गतपाठे मया उक्तमासीत्। अकारः हाँ, अन्तं वकारान्त धातु अस्ति, तेन सह उपधायाः दीर्घ भवति। धन्यवाद। अत्र कृ धातु अस्ति प्लस तनादिगणस्य विकरण प्रत्यय उ इति आगच्छति, करोति इति रूपं भवति। स्वादिगणस्य श्नु विकरण प्रत्यय अस्ति, ची धातु चिनोति इति आगच्छति। सो the anga will be chinu, and when we are using a tip pratyaya, tip tas jhi sip thas tha nip vas mas, out of this only ti si mi are pit pratyayas which affects the gunadesha, and other 15 are apit pratyayas which stops the guna vruddhi. Last time we had discussed that. Okay, so when I am making a rupa of chinoti, chinu dhatu, so the chinoti, chinoshi, chinomi, parantu chinutah, chinvanti, chinutah, chinutha, chinvami. Okay, chinvami atra agacchati, chinvavah, chinomi, chinvavah, chinvamah. So we are not affecting any gunadesha here. There is a yang and uvanga adesha that will come to, we will come to later on when we'll touch this gana. Etavat paryantam avagatam va? We are just doing the revision of what we have already covered so that you can be again at par. Astu. Now anga karyam. Kim nam angam? Yasmat pratyaya vidis tadadi pratyayengam. Kim vadati idam sutram? Sujata bhagini vadati va? यस्मात् प्रत्यय विधि तदा Tadadi pratyayengam. Kim vadati idam sutram? What does this sutra say? सुप्रत्यय आप हिंदी में बोल सकते हैं, कोई बात नहीं, शांति से। ये सूत्र हम लोग ने बहुत बार किया हुआ है और ये बहुत ही इंपॉर्टेंट सूत्र है, इसलिए मैं बार बार फिर से रिवाइज कर रहा हूँ। सुख प्रत्यय आप उसको तोड़िए। यस्मात् प्रत्यय विधि तदादि प्रत्ययेंगम। प्रत्ययंगम क्या बोलता है सूत्र? जिसके बाद प्रत्यय लगता है, ठीक है, वो प्रत्यय के लिए उसके पहले जो जो चीज है, वर्ण समुदाय है, उसको अंग संज्ञा होती है। राम प्लस सु, तो सु भी प्रत्यय है, तो राम प्रकृति हुआ, तो राम के बाद में सु का विधान हुआ, प्रथमा विभक्ति एक वचन, तो सु प्रत्यय के लिए राम जो वर्ण है, चार है, रेफ, आकार, मकार और अकार, ह्रस्व आकार, ये चार वर्ण समुदाय है, उसको अंग संज्ञा होती है। अब जो भी कार्य होंगे वो अंग को होंगे।
केवल म को नहीं, पूरे म को। अंग के लिए कहा गया है। वो 4 है, वो राम और वो पूरा अंग है। वो जो सु प्रत्यय है उसके लिए वो अंग है। 4 वर्णों का समुदाय राम, हाँ वो पूरा का पूरा अंग है। हाँ ठीक है। हाँ तो ये अंग हाँ कार्य जब हम लोग करते हैं तो उसके भी स्टेप्स होते हैं। जैसे यहाँ पर देखिए, मैंने एग्जांपल दिया, राम प्लस सु, अत्र सु प्रत्ययस्य अंगम भवति राम इति। पठ प्लस शप प्लस तिप। ना ये ध्यान से सुनिए, क्योंकि पहले हम लोग पठ और तिप लगाए। तिप मतलब लट लकार का एक वचन प्रथम पुरुष। एक वचन। अभी मैंने कोई और प्रत्यय नहीं लगाया बीच में। तो अब खाली पठ और तिप आप देखिए, तो पठ तिप जो लिखा है यहाँ पर, तिप के लिए पठ वो अभी अंग है, अभी। बट अब उसका सेकंड स्टेप क्या होगा? जब हम लोग अभी पढ़े हैं कि जब हम लोग सार्वधातुक प्रक्रिया करेंगे कर्तृर्थ में, तो बाय डिफॉल्ट शप करके विकर्ण आएगा। तो शप विकर्ण आ गया, बीच में आके बैठ गया। अब पठ को ती नहीं दिखता। आप ये 3 अंगुली लीजिए, ये पठ है, ये शप है और ये ती है। पहले ये शप नहीं था, तो पहले पठ को ती दिखता था। अब बीच में शप आ गया, तो अब पठ को ती नहीं दिखता है। तो अभी शप के लिए पठ है वो विकर्ण है, सॉरी, पठ के लिए सॉरी, शप के लिए पठ है अंगम। वो अंग है, अंगम अंगम अंग है। अंगम अंग है। शप के लिए पठ है वो अंग है। और ये ती के लिए क्या है? पठ पठ और शप and मिला शप करके is जो अंगम। आएगा, आप ये ध्यान रखिए, शप इसका अंग नहीं है। पठ और शप मिला करके जो आएगा, जो रूप आएगा, वो इसके लिए अंग है, ती के लिए। लास्ट क्लास में किसी ने क्वेश्चन किया था मुझे, ये शप क्यों नहीं आएगा? क्योंकि शप में प्रकृति नहीं है। कोई प्रत्यय दूसरे प्रत्यय का अंग नहीं बन सकता, उसमें प्रकृति होनी आवश्यक है। प्रकृते है आवश्यकता वर्तते यदा अंगस्य आवश्यकता अस्ति चेत्। अस्तु, एतावत् पर्यन्तम् अवगतम्? धातुः प्लस विकर्ण प्रत्यय प्लस तिङ् प्रत्यय इक्वल टू तिङन्तम्। अत्र पश्यतु, तिपः अंगमस्ति, पठ प्लस शप इक्वल टू पठ। व्हेन आई एम एडिंग पठ एंड it becomes patha, and patha together will become the anga or ti, patha ti. Now कीदृशः ayam angah? This type of anga having अदन्तः। ह्रस्व आकार, अदन्तम् अदंत अंग। उत्तमम, अदंत अंग। अन्ते। अन्ते ह्रस्व आकार विद्यते। अन्ते अकारः, ह्रस्वकारः। अत अन्ते यस्य सः, सा अंग अदंत। अत अंगे अन्ते यस्य सः, सः अदंत। अत मतलब तपरस तत्कालस्य, हम लोग ने आगे पढ़ा था। हम लोग को कोई भी एक ह्रस्व दीर्घ या प्लुत बोलना है तो उसके साथ में हम लोग त लिख देते हैं। हम लोग बाय इफ आई से अवर्ण बोलेंगे, तो अवर्ण बोलने से मैं आकार का भी ह्रस्व का भी ग्रहण करूंगा, आ जो दीर्घ है उसका भी ग्रहण करूंगा, और आज अ जो प्लुत है उसका भी ग्रहण करूंगा। परंतु यदा अहम अत् वदामि वा आत् वदामि तर्हि केवलं ह्रस्व आकारस्य अथवा दीर्घ आकारस्य एव ग्रहणं भवति। अस्तु, तो अतो दीर्घो यई, ये सूत्र आएगा। अदंत अंग के बाद में यय प्रत्यय होने से दीर्घ होता है। तो किसको दीर्घ होता है? ह्रस्व आकार को। तो आ वदामि, वदावह, वदामह क्यों आता है? यय प्रत्याहार के बाद में है, उत्तम पुरुष में। सूत्रं पुनः वदतु महोदय। अतो दीर्घो यई। आएंगे हम लोग आएंगे, डोंट वरी। इदानीं यदा धातु प्रत्ययोः मेलनं भवति, सो व्हाट वी हैव डन लास्ट टाइम, धातोः अथवा अंगस्य
अङ्गम् अन्तिमं द्रष्टव्यं किमस्ति अन्तः द्रष्टव्यम् अदा अङ्गः अस्ति स अदन्त अस्ति अथवा अनदन्त अस्ति the one which terminates in Hrasva Akara or which doesn't terminate in Hrasva Akara. This is the two big groups, Hrasva Akara and the rest. It can be Abhyasta also. Like Edha plus Shap, Shap. So we have done this, Krinati, Shaknoti. So now here, now this Tudadi Gane Likh Dhatu Asti. Tudadi Ganasya Vikran Pratyayah Kaha. वदतु तुदादिभ्यः Yes, the तुदादिभ्यः शः तुदादिभ्यः शः सो तुदादि गण की धातु को शः विकरण प्रत्यय लगता है सो तुदादि श एंड तिप सो अब देखिए ये श के लिए ये लिख हुए है वो अंग है वो कैसा अंग है यहाँ पर आप देखिए ये हलंत अंग है और इसकी उपधा कैसी है उपधा इगंत है अदुप सॉरी इदुपद है इकार ह्रस्व इकार है उपधा में ठीक है सो उपधा हम लोग उसको भी हम लोग को इगंत जो उपधा होती है इक उपधा इदुपद जो सॉरी इगुपद जो बोलते हैं इगंत उपधा को गुण होगा जब जब प्रत्यय जब आपको सार्वधातुक प्रत्यय होंगे तब that's why it becomes lekh हाँ लेख जब बाद में जब उसके बाद में सार्वधातुक आर्धातुक जैसे गुण होगा और या फिर पुगंत लघुपद से गुण होगा ठीक है परंतु कब आएगा जो पित्त प्रत्यय होगा अपित प्रत्यय में नहीं आएगा क्योंकि आप यदि आप फॉर एग्जाम्पल आप समझिए कि ये धातु यदि भवादि गण में होती तो भवादि गण के लिए कर्तरी शप ये शप विकरण प्रत्यय है शप है वो पित्त है यदि वो पित्त भवादि गण में होता तो उसको लेख होगा किंतु यहाँ पर श है शः सार्वधातुक अस्ति परंतु अपित अस्ति पित्त नास्ति अनेन गुणवृद्धिः निषिध्यते अवगन्तुं शक्नुवन्ति वा What I am trying to describe is the difference between pit and apit. What does they do? So only in 18, Likadatu, this again, this akaram will not be there, sir, because that is no, I'm not. Lik and sha, we are combining together. Shakara asti, tasmadabi shakarasya talav shakarasya it sanya bhavati, lashakva taddite sutrena. Akara eva avashishyate. Now this likha and a will combine together to form a likha adantanga. Okay, right. Okay, adantanga, correct. Adantanga. Now correct, we have to identify based on this. Now likha is an halant dhatu or halant anga. Now for this shap, or sorry sha. After the sha, now after the it sanya, this becomes a. अस्य गुणः कीदृशः अस्ति शकारस्य इत् संज्ञा भवति शकारस्य इत् संज्ञा भवति अनेन सः षित् अस्ति सार्वधातुक अस्ति परन्तु पकारस्य इत् संज्ञा नास्ति अनेन सः अपित् अस्ति Now why I am telling you apit and apit? We had learned the sutram last class. Sarvadhatukam apit. Sarvadhatuk pratyayeshu ye pratyayah pit na santi. Te sarve pratyayah apit santi khalo. Apit, I can say which are not pit is called apit. And all apit pratyayas have been called gitvat sarvadhatukam apit ityanena sutrena. ये अपित प्रत्ययः सन्ति ते सर्वे प्रत्ययः गित्वत् भवति So Mahodaya 9 pratyas अस्ति चेत् तत्र 3 pratyas are pit No, why take 9? Take 18 pratyas including atmanepadi pratyas. 18 pratyas. Okay. So out of 18 pratyas in the lat lakara only 3 pratyas are pit. Tip, sip and mip. Because in this pratyas there is a pakara. In all other pratyas there is no pakara.
Sir, what is id bhavati, sir? Id bhavati? Which one? Ngitvat. Git, Is git. it Gitvat Git. bhavati. Git. When I Git say is- git, Gitvat. when the pratyaya is either git or kit, it will stop any gunadesha or vruddhi. Guna vruddhi nishedhyate, because it will by the sutram called kingati cha. Ngiti cha. Kingati cha or giti cha, whatever you tell. Kit, git and git pratyaya. How do you write that? This thing, sir? Ngakara, kakara, vikara, tikti. Ngiti हाँ. cha. Ngakara. Kavargiya panchama varade. द्रष्टुं शक्नुवन्ति वा? Am. Mahodaya. Some also puts extra kakara in the before, because it includes git pratyaya also, gakara, Am. gnu pratyaya. King teacher. Okay. So here sometimes you will Niticha. find double key. Like, wait, sorry. Sometime you will find another like this one, teacher, because this kakara is kakara. not actually a kakara, it is a gakara. It is Mm. Tattva sandhi bhavati atra. हाँ, तत्र चत्व संधि भवति. गकार, ककार and kavargasya panchama gakara. Three pratyas. Three types of pratyas basically. Okay? Okay, sir. So Dhanyawad. kit pratyaya, git pratyaya and ngit pratyaya. Three types of pratyas which prohibits the guna and vruddhi. Okay? So what Panini has done is sarvadhatukam apit iti sutrena panchadash ye apit pratyayah santi tan pratyayan gitvat akarot. Idanim yada git bhavati tari kingati cha iti sutrena gitvat tari gunavruddhi nishedha bhavati. Nishedha. Panini, whatever Panini is doing, there is a reason for each and everything. So nothing, even a matra he wastes. Okay. So as we have seen, anga will be of two types basically. Adanta anga ending with rasva akara and anadanta anga which doesn't have a rasva akara. It can be akara, ikara, okara, ukara, anyone. And based Ajanta. on ajanta. Ajanta can be anything. So 4 ganas will have adanta anga. 1, 4, 6 and 10. Now what are these ganas? 1, 4, 6 and 10. I would like to ask you. Bhavadi. Bhavadi gana, first one. अन्य कोपि न मैथिली भगिनी प्रयत्नं करोति. 1, 4, 6, 10. If I say, what are these ganas? Bhavadi, Swadi. Swadi. No, Divadi. Swadibhya. Divadi. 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 4. 1, 4, 6. 6 is? Swadi. Ek nimisham. Dudadi. Rudadi. Suradhigana. No. Rudadi nasti. Sudadi and Rudadischa. Suradi. Sudadi, Sanadi and Churadigana. I have done. पुनः एकवारं वदतु भगिनी. Bhavadi. Bhuvadigana, Divadigana, Tunadigana and No, Tunadina. Tudadi. Sudadi. So Bhavadi ganasya vikarana pratyaya asti shap. So shakarasya संज्ञा भवति, पकारस्य संज्ञा भवति, आकार एव अवशिष्यते. पुनः दिवादिभ्यः शन नकारस्य संज्ञा भवति, शकारस्य संज्ञा भवति, यकारस्य केवल यकार नास्ति, यकार प्लस अकार अस्ति.
तर्हि स एव अपि अदन्त अङ्ग। पुनश्च तुदादिभ्यः शः, अत्र श इति विकरणप्रत्यय, शकारस्य संज्ञा भवति, अकार अवशिष्यते। सो दिस आल्सो अदन्त अङ्ग। चुरादिभ्यः णिच् प्लस् शप् अय इति श्रूयते। So this is also a akara, adanta anga. अदन्तम् So why I am asking 1, 4, 6 and 10, and why we have done that karika, vadadyadi, juhotyadi, divadi, swadi revacha, tudadibhya, rudhadibhya, tanukriyadi churadayah. This is the sequence of the ganas. And But that is why, mostly, only in these 4 ganas, most of the dhatus are there in these 4 ganas. No? yeah, most dhatus of 1700 dhatus will be covered in this adantanga. Adantanga have 1700 dhatus. So if you know the anga, so we'll have the 1700 dhatus rupa siddhi in sarvadhatuk lakara. Okay, when there will be an ardha dhatuk lakara, then the ardha dhatuk lakara will ask the dhatu whether you are compatible for idagam or not. इडागम ईडागम भवति वा न, तव ईडागम अस्ति वा, धातु अपि वदति मम अस्ति, तव अस्ति वा, तर्हि यदा प्रत्ययः अपि भवति यत् मम अपि अस्ति, अनेन ईडागमो भवति, मम भवति, अन्यथा न भवति. Idagam happens when both dhatu as well as pratyayas are set or wet, अन्यथा न भवति. यदा धातु अनिट् अस्ति परन्तु प्रत्ययः सेट् अस्ति तदापि न भवति. धातुः सेट् अस्ति प्रत्ययः अनिट् अस्ति तदापि न भवति. भारती भगिनी, किमपि प्रश्नः अस्ति वा? मनसि किमपि न पृच्छति, केन कारणेन? पुनः एकवारं तूष्णीं तिष्ठन्ति अस्ति महोदय, पुनः एकवारं महोदय, अनिट् सेट् कॉम्बिनेशन. अनिट्, सो इट् इटा सह वर्तते, इटा सह वर्तते इति सेट. इट के साथ में जो होगा वो सेट, जिसको इडागम होगा, सेट. स इट सेट. अनिट जिसको इडागम नहीं होगा, न इट अनिट. हाँ, वा इट वेट ऑप्शनल भवति. पक्षे इडागम भवति, अन्यत् पक्षे इडागम न भवति. सा प्लस इट इज इक्वल सेट, करेक्ट. वा प्लस इट इज वेट. This is sa plus it na, but this is a basically samasa. Ita sah vartate, sah bahurihi samasa, sah purvapad bahurihi samasa. So set. Anit is equal to na vartate it yasya sah, naya bahurihi samasa. नई बहुव्रीहि. हाँ, and va it equal to optional. पक्षे अस्ति, पक्षे नास्ति. Va it wet. So both of them I will ask each other whether you have the property of idagama or not. So if both have the property of idagama, the idagama will happen. Patha plus sya plus ti. Sya is an ardha dhatu pratyayah. Patha is a dhatuhu. Both have the characteristics of idagama. So ikara will be agacchati anayoho madhye. Patha plus it plus sya, patishyati iti rupam bhavati. Similarly, idagama will happen only between set and set only. Yeah, set and set, or set and wet, or wet and wet. Okay, धन्यवाद. Because wet is va it optional. You may or may not do it. In one paksha there will be an idagama. There are two types of rupam. One is with idagama, one is without idagama. Okay. Set plus set or set plus wet? Or wet plus wet, wet plus wet. Okay, sir. Thank you, sir. Vadi, Divadi, Tudadi, and Churadi. 4 ganas have 1, 4, 6, and 10 have Adanta Anga. And rest
6 ganas will have anadantanga, including abhyasta. So adadi gana asti tasya shabluk bhavati, रुधादि गणस्य श्नम, स्वादिभ्य श्नुः, क्र्यादिभ्य श्ना, तनादिभ्य उः। एंड अभ्यस्त जो त्यादि का जो शप कर्तरी शप से आया उसको श्लू होता है, उसके बाद में श्लू बैठ जाता है तो उसका लोप हो जाता है। बट देयर इज अ स्पेशल कैरेक्टरिस्टिक्स ऑफ श्लू, इट अफेक्ट्स द्वित्वम। दा धातु अस्ति, शप श्लू आगच्छति, अनेन शपः गच्छति, श्लू अपि गच्छति, परन्तु श्लोः कारणेन तस्य द्वित्वं भवति, ददाति, दधाति, जुहोति एतादृशं रूपाणि भवन्ति। So second and third ganas totally that vikarna pratyaya lopah bhavati Mahodaya. लोप भवति। Okay. One is a look, आम् shabluk bhavati अधिप्रभुतिभ्य shap, and then one is shlu. Shlau is the sutram, so make affects the dvitvam. Okay? अस्मिन् कोऽपि सन्देहः अस्ति वा एतावत् पर्यन्तम्? So same rule followed in Sananta also Mahodaya. Yeah, yes, same. Sananta also. There are 5 types of pratyaya which gets dvitvam. Sun, young, then lit, chung, and shlu. Okay. So there are, when we are forming an anga, we have to do 5 steps. Panchopanga karyani. विकर्ण प्रत्ययस्य योजनम, यथा धातुः अस्माभिः स्वीकृतं, गणानुसारेण तस्य विकर्ण प्रत्ययस्य योजनम, यदा सार्वधातुक प्रत्ययः भवति, सार्वधातुक कर्तृर्थे भवति। आर्धधातुकस्य कृते गण विकरणस्य आवश्यकता नास्ति, लकार विकरण अस्ति चेत् आगच्छति, अन्यथा किमपि न भवति। अस्तु, सार्वधातुके लकारवाच्य कर्तृवाच्ये एव गण विकरण भवति। कर्मणि प्रयोगे भावे प्रयोगे केवलं यक् प्रत्यय आगच्छति, यत् अस्माभिः दृष्ट। सार्वधातुके यक् इति सूत्रम्। प्रत्ययादेशः, लकाराणां स्थाने प्रत्ययेषु परिवर्तनं भवति, प्रत्ययानां रूपेषु किमपि परिवर्तनं भवति, लकाराणां कारणे तस्मिन् अनेन प्रत्ययादेशः इति नाम्ना भवति। प्रत्यय में कोई भी परिवर्तन होता है तो उसको प्रत्ययादेश बोलते हैं, और धातु में कोई परिवर्तन होता है तो उसको धात्वादेश बोलते हैं। So why we are saying that तप टिप तस झी सिप थस थ मिप वस्मस, इसको हरेक को दशो लकार में डिफरेंट आदेश हुआ है। इसको ती सी मी उसका होगा, लोट लकार में तू तह अंतु होगा, और बाद में आप लंग लकार में त ताम अन होगा। वो सभी को अलग अलग आदेश हुए हैं। सो दिस आर चेंजेस इन द प्रत्यय बिकॉज ऑफ द लकार, कॉल्ड प्रत्ययादेशः। ती स्थाने हि भवति, हि स्थाने धी भवति इति इत्यादयः आदेशाः भवन्ति। धात्वादेशः, धातौ परिवर्तनं भवति, प्रत्ययानां कारणे धातौ परिवर्तनं भवति। कथं सूत्रमस्ति, दंश संज स्वंज स्वंजां शपि, शप विकरण परे भवति चेत् दंश संज स्वंज एतेषु धातुषु परिवर्तनं भवति, तस्य नकार लोप भवति। I have given an example. We'll see once we are come across the formation. So dansha will become dasha, sanja will become saja, and swanja will become swaja. Nakara lopa bhavati because of the shap vikarana. Similarly, shan vikarana asti, यदि ओकारांत धातु हो ओकारस्य लोपो भवति। ओतश्यनि इति सूत्रमस्ति, धातो ओकारस्य लोपो भवति। शन प्रत्यय परे, शन प्रत्यय किसमें है?
कौन बोलेगा? शन प्रत्यय कस्मिन् गणे अस्ति? फोर्थ गण दिवादिगणम् दिवादि दिवादिगण हाँ, उत्तमम्। तर्हि अत्र शो प्लस शन प्लस ति, अत्र शकारस्य ओकारस्य ओकारलोप जातः, तर्हि श्यति इति रूपं भवति। छो प्लस शन प्लस ति क्षति इति रूपं भवति। This has been affected because of the pratyaya called shan. Because of the shan, there is change or the parivartanam in the dhatu. So all the divadi gana dhatus belong to ओकारंत धातु, okaranta dhatus. हाँ, ओतश्यनि, ओ उक्तम उक्त खलु, आम्, ओकार आम्. अस्ति चेत् ओ एंड तपर कृतम्। नाउ अतिदेशः, यत् अस्माभिः दृष्टम, जो कुछ वो नहीं है वो हम लोग उसको मान लेते हैं, वो अतिदेश है। स्या मम कोऽपि पुत्रः नास्ति तर्हि अनाथालय यदि तत्त्वात् तस्मात् अहम् एकं बालकम् अहं गृहम् आह्वयामि, अहं स्वीकरोमि मम पुत्ररूपेण, तर्हि स मम पुत्र भवति। ये अधिकाराः मम औरसपुत्रः यदा प्राप्नोति, स एव अधिकाराः तेव अधिकाराः मम दत्तकपुत्र अपि प्राप्नोति। अस्तु? So this is, although this is not my, what I say, my own side or own son, does not come from my own blood. So even though he will get the same adhikaras as my own son would have got. Similarly, when we are doing a puja, we are putting betel nut in place of Ganapati or Navagraha. When we are doing a Navagraha puja, we are putting 9 different betel nuts in place of the sun, moon, Rahu, Ketu, Mangal, Shani. So what are they? They are not betel nuts. We have kept them before the puja, they were betel nuts. But after the puja, when we have done the puja, that they have become Navagrahas. Then we are doing the puja, we don't see them as betel nuts anymore. This is called Atidesha. And where the Atidesha comes, this Sarvadhatukam apit. Sarvadhatuk lakareshu yeya pratyayah apit santi te gitvat bhavati. Sarvadhatukam apit. Atra pashyantu पंचम वर्ग कवर्गस्य पंचम वर्गस्य इत्संज्ञा कुत्रापि नास्ति। टिप् तस्झि सिप् थस्थ मिप् पस्मस् त अतां छ थास् आथां थम् इट् वहि महि एते प्रत्ययाः सन्ति। एतेषु कुत्रापि नकारस्य इत्संज्ञा नास्ति कवर्गस्य पंचम वर्णस्य, परन्तु एतेन सूत्रेण सार्वधातुकम अपित्, सार्वधातुक लकारेषु ये अपित् प्रत्ययाः सन्ति ते ङित्वद् भवति इति पाणिनिना अतिदेशः कृतः। So this has been atidesha, that these, although you are not a git pratyaya, but I tell you that you are a git pratyaya, and just because you are a git pratyaya, you will effect a badha for the guna and vruddhi. You will stop in case of any guna and vruddhi. Avadeyam Mahodaya, is this? No. No, avadheyam na. Ah. Avadheyam is to note down. So it is called Exception. So this is an atidesha. Ye pratyayah git nasti, parantu vayam api tan pratyayan gitvat manyamahe. Okay. So sarvadhatukam apit 1, 2, 4 the sutrena ye apit pratyayah santi sarvadhatuk pratyeshu te gitvat bhavati. Khalo?
अवगन्तुं शक्नुवन्ति वा सर्वे? Only in think pratyaya. No, सर्वे 18 pratyas. तत्र तिङ् प्रत्ययेषु obviously सार्वधातुक प्रत्ययेषु ये अपित् प्रत्ययाः सन्ति ते प्रत्ययाः ङित्वद् भवति. So even if Mahing is there, sir? Mahing no, is mahing, that gakara is to just to complete the pratyahara. It is not a part of the gakara is not a part of the pratyaya. Mahi is the end. Mahi, because he vahi mahi is a pratyaya. Okay. Gakara is added to complete the pratyahara of ting and tang. It is not part of pratyaya. धन्यवाद महोदय. अस्तु, एतावत् पर्यन्तम् अवगन्तुं शक्नुवन्ति वा? Mohoday, what is the difference between then Adesh and this Atidesh? Because there also in Adesh also we say like that, no, that this is instead of this something else. We No, are instead of this, no. You have to do this. This is all adesha. When we are doing iko yanachi, ikasthane yana adesha bhavati. right. But here it is not an adesha. It is called atidesha. He is not an ika. Even though he is not an ika, we have to understand that he is an ika and we have to effect the changes. Okay, so because adesha happens only at the place of ika. Ikasthane yana adesha bhavati. परंतु ये प्रत्यय यत्र यत्र इक नास्ति तत्रापि यदि यण मया आदेशः करणीयः तर्हि this comes to atidesha. So something which is not there, we are considering that. Exactly. Dhanyawad. Mahodaya, can you just explain this Ngitavat once more? I'm coming. So Gitvat, what does it do? So this is, I'll come gradually. Gitvat, it does what? There is a sutram called Kingaticha. Kit, Git, and Nt pratyaya. What are Git pratyaya? Kit, Git, and Git pratyaya having a it sanya of a kakara, gakara, and kavargasya panchama Ngit varana. Like ta, ktavatu, they are Kit word, are called Kit. Chang pratyayah asti, kyang pratyayah asti, te pratyayah Git pratyayah. Nakarasya it sanya bhavati. Gsnu iti kaschit pratyayah asti. Gsnu. Ga sa nu. So tatra gakara विरलमेव किल. Viralam asti parantu asti khalu. Asti. So for example, I have to add that. Tari gsnu pratyaya asti. Tatra gakarasya kavargasya tritiya varnasya it sanya bhavati. So this all are called Kingaticha iti sutrena tasra guna vruddhi badhate. Astu. So dvitvam kutra bhavati? Lit asti. Lit lakare dvitvam bhavati. San asti, chang asti, yang asti, shlu asti. Ye pratyayah santi tesham karanena tesham dvitvam bhavati. Astu? These are also a part of the Anadanta group. But why I have done it separately? Because there will be some change in the pratyaya. Because these are called abhyasta anga. When I am, who knows the abhyasa and abhyasta? Can anyone tell me? What is abhyasa and what is abhyasta? We have done that before. In the abhyasa means para plus, suppose para plus para, dvitvam will come. The first one is called abhyasa. Para kutah agacchati. Give us an example of dhatu. Da dhatu asti. No, dha dhatu asti. Lit lakare dvitvam bhavati. Yada dvitvam bhavati. Tadha tatra dvivaram yojayati dhatuhu. Pradhamam dhatu same, then second one when it is done like that, the first one becomes abhyasa for the second one. Sutram manasi asti va?
सूत्रं मनसि नास्ति महोदय। अभ्यासस्य पूर्वोऽभ्यासः पूर्वोऽभ्यासः पूर्वाभ्यासः करेक्ट् अहं यत् पठितवान्। पूर्वमस्ति स अभ्यासः। Then आम्। what is the combined form and the abhyasa and the original dhatu? What combined they are called in combined form? What are they called? In the pura abhyasaha, the second letter will get lopaha. No, I'm not telling. Say for example, you have done dada. Now what is that dada becomes together called? Abhyasta. Abhyasta. Sutram manasi asti va? न महोदय। Ube abhyasta. पठितवान् मनसि नास्ति महोदय। अभ्यस्तं ubhe abhyastam abhyastam ubhe abhyastam उत्तम। सही। सो उभ्यस्त धातु जब होती है तो उसको अनदंत अंग हो जाएगा। उसमें क्या चेंजेस आएगा धातु आपको उसमें? जैसे अंति है तो अति होगा, अंतु है तो अतु होगा, और लंग लगार में अन है तो उ होगा। ये थोड़ा चेंज अभ्यस्त में आएगा। So first we'll say the Sankshipta Anga Karyam. So Anga will be Adanta, then the all Akaranta or Ajanta Dhatava अथवा Ajanta Anga अस्ति। कीदृशः अंगः अयं भवितुम् अर्हति? अकारान्तः धातवः सन्ति, आकारान्तः भवति, इगन्ताः भवन्ति। इगन्ता इत्युक्ते इ उ रे रे। पुरन्त अनन्तरम् एजन्त धातवः सन्ति। A O I O, एजन्त धातवः, ending with A O I O. So we have classified these dhatus ending with an acha into at, adanta and the rest, having iganta separately and ejanta separately. Iganta and ejanta, why I am coming? Because iganta will have a guna sanya, guna, right? By which sutram? Adenguna. Guna is adenguna. Adenguna is the kit which sutra imparts? Which sutra imparts the gunadesha? that सार्वधातु आर्धधातुकयोः अनेन इगन्तस्य अंगस्य गुण भवति। So igantasya angasya, so if that is why I have classified it separately. Dhatus ending with e, u, r and re will be have a guna. Corresponding e will change to a, u will change to o, ru and r will be corresponding change to al and ar. एजन्त धातुषु किमपि न भवति, केवलम् एचो यवायावः यान्तवन्तः। नाउ हलन्त धातु अस्ति। कीदृशः इति अस्माभिः द्रष्टव्यम्। अदुपद धातुः, उपधायां ह्रस्व अकार अस्ति, अत् उपधायां वर्तते सः। पुनश्च इदुपद धातु, उदुपद ऋदुपद, ह्रस्व इकार, ह्रस्व उकार, ह्रस्व ऋकार। Mind that ह्रस्व, not दीर्घ, ह्रस्व। उपधायां ह्रस्व इक वर्ण स्यात्। Like लिख, अत्र उपधायां ह्रस्व इकार अस्ति। So this is called idupad. Okay. Now pit pratyaya pare ankaryam bhavati sutram sarvadhatuk ardhatukayoho and puganta laghupadasya cha. So what are pit pratyayas? Yasmin pakarasya sanya bhavati sa pit pratyayah. अवगन्तुं शक्नुवन्ति वा? अत्र यदा वयं पश्यामः तिप् तस्झि सिप् थस्थ मिप् वस्मस् तिप् सिप् मिप् एतेषु पकारस्य इति संज्ञा भवति। अनेन एते प्रत्ययः
पित् भवन्ति। अवगन्तुं शक्नुवन्ति वा? आं महोदय। इदानीं पश्यन्तु, त आतां झ थास् आतां त्वम् इट् वहि महिङ् एतेषु कुत्रापि नास्ति अपित्। अपित् प्रत्ययाः सन्ति। So automatically they will become artha dhatu. हाँ, so in the सार्वधातुक प्रक्रियायां सार्वधातुक लकारेषु ये प्रत्ययाः अपित् सन्ति ते ङित्वत् भवति। Okay. सार्वधातुक लकारेषु लट् लोट् लङ् विधिलिङ्। सो आहत्य सार्वधातुक प्रत्ययः 90 प्रत्ययाः सन्ति। चतुस्सप्ततिः तिङ् प्रत्ययः। 18 into 4 72 plus tat tat. We have in the lot lakar there are two rupas, tu tat tamantu shunya tat tamta ani ava ama. There are two tat. Yeah, because So of the there are sandhi. these are two added. So 74 ting pratyayas. 7 vikran pratyayas starting with shap, shan, shnu, shna, shah, shnam. 9 krut pratyayas. Shatra, shanaj, etadashah. एतेषु केवलं 14 प्रत्ययाः एव पित् प्रत्ययाः सन्ति। Out of 90 पित् सार्वधातुक प्रत्ययाः, only 14 are पित् प्रत्ययाः. So you have to remember only 14. In all the 4 lakaras and 7 vikran pratyayas and 9 krut pratyayas, you have to remember only 14. If you remember 14, the rest all are apit pratyayas. Okay. Now, pit pratyayas are also divided into ajadi and haladi, starting with a swara, starting with a consonant. Okay. What are the pit pratyayas now? Ajadi pit sarvadhatuk pratyaya. Ani, ava, ama, ai, avahai, amahi, and shap. आनि आव आम लोट लकारस्य प्रत्ययः, लंग लकारस्य प्रत्ययः, ऐ आवहै आमहै दिस लोट लकारस्य आत्मनेपदी प्रत्ययः, शप इति विकरण प्रत्ययः। हलादि पित् सार्वधातुक प्रत्ययम् ति सीमि तूत स। ति सीमि लट् लकारस्य प्रत्ययः, तु लोट लकारस्य प्रत्ययः, त स लङ् लकारस्य प्रत्ययः। त ताम अन् स तम त अम व म लङ् लकारस्य प्रत्ययः। So in the लङ् लकार we have ta sa and So tip sip mip ta sam In this ajati pit sarvadhatukam, Mahodaya, ani ava, can you give an example of that? Bhavani, Vadani, Patani. Lot lakarasya No, pratyaya. where does lakarasya pratyaya. Where does the pit come? I'm seeing. No, they are not. See, basically, this is all are part of the tiptas jhi, sipthasta, mipvasmas. So, ani is basically ani, ava, ama. Ani is basically a mip pratyaya. मिप को आने को आदेश किया है। सिमिलरली आप देखिए लंग लकार में त स और है, वो भी तो तिप सिप और मी है, तिप सिप मिप। तो उसको भी पित प्रत्यय है, उसको इसको चेंज रूप चेंज किया है, उसको आदेश किया हुआ है, इसको प्रत्यादेश बोलते हैं, प्रत्यय में परिवर्तन। तो ये 14 आपको याद रखना है। हलादिपित प्रत्यय 6 है, अजादित प्रत्यय 8 है, उसमें शप लेकर के। एक बार आप पढ़िए, कोई पढ़े, आप सभी एक एक बार पढ़ेंगे। देख रहे हैं सब, क्लियर हो रहा है सबको? भारती भगिनी पठतु एकवारम्। पित् प्रत्ययाः द्विविधाः भवन्ति। अजादिपित् सार्वधातुक, हलादिपित् सार्वधातुक। एवमेव वदतु। अजादिपित्
सार्वधातुकप्रत्ययः आनि आव आम अम् ए आवहे आनि ए आव नास्ति आमहे ऐ ऐ आम् ऐ आवहे आमहे शप् आमहै आवहै हा, आमहे आवहे आमहे लट् आमहे लकारस्य प्रत्यय शप् शप् मध्ये शप् हलादि पित् सार्वधातुक प्रत्ययः ति सि मि तु त स उत्तमम् इत्येव। उत्तमं कार्तिकेय महोदय भवान् एकवारं वदतु। अजादिपित् सार्वधातुक प्रत्ययः आनि आव आम अम् ऐ आवहै आमहै सेप् शप् हलादिपित् सार्वधातुक प्रत्ययः ति सि मि तु त स। उत्तमं मैथिली भगिनी। अजादि पित् सार्वधातुक प्रत्ययः आनि आव आम अम् ऐ आवहै आमहै शप् हलादि पित् सार्वधातुक प्रत्ययः ति सि मि तु त स। उत्तमं रीटा भगिनी वदति वा? अन्म्यूट् भवतु आदौ। अजादि पित् सार्वधातु प्रत्ययः आनि आव आम अम् ऐ आवहै आमहै शप् हलादि पित् सार्वधातु प्रत्ययः ति सि मि तु त स। उत्तमं श्री गंगाशेखर महोदय। अजादि पित् सार्वधातुक प्रत्ययः आनि आव आम अम् ऐ आवहै आमहै शप् हलादि पित् सार्वधातुक प्रत्ययः ति सि मि तु इत् त स। कुमुद जी आप बोलिए। पित् प्रत्ययः द्विधा भवन्ति आहत्य 14 प्रत्ययाः तिङ् आप खाली इतना ही बोलिए। अजादि पित् और हलादि पित्। पित् सार्वधातुक प्रत्ययः आनि आन आनि आव आम अम् ए आवहे आमहै हलादि पित् सार्वधातुक प्रत्यय ति सी टू त टी सी मी है नहीं ति दिख रहा है सि क्या? मि किंचित ति सि मि तु त स। ठीक है थैंक यू। सुजाता जी आप बोलिए। हाँ अजादि पित् सार्वधातुक प्रत्ययः आनि आव आम अम् ऐ आवहि आमहि शप् हलादि पित् सार्वधातुक प्रत्यय ति सि मि तु त स। उत्तमं चित्रा भगिनी वदति वा? चित्रा भगिनी उषा भगिनी अस्तु तेजल भगिनी वदति वा? नास्ति ओके। महोदय मम एकः सन्देहः अस्ति महोदय। अत्र हलादि पित् सार्वधातुक प्रत्ययः ति सि मि इट् मीन्स टिप् सिप् मिप् that is fine. Tu ta sa how they become they get the tu is basically is a लोट लकारस्य प्रत्यय। okay टी को तू आदेश होता है। okay टी को तू आदेश होता है। भवतु अस्ति भवतु प्रथम पुरुष एकवचने so basically is a tip pratyaya. The adesha will be tu, but the characteristics won't change because it is a prit pratyaya. Similarly abhavat abhavah sakara अस्ति तस्य विसर्ग भवति खलु अभवः yes अभवत् अभवः but because they were originally prit pratyayas ti tas jhi so tu ta and sa sakara
Sakar is basically Madhyam Purush Ekvachan. See. And this is Ani, Ava, Ama, Uttam Purush, Lot Lakar, Uttam Purush Ekvachan, Dvivachan and Bahuvachanam. Uttam Purush Ekvachanam, Va, Ma. Then I, Avahai, Amahai, Lot Lakarasya, Atmanepadi, Uttam Purushasya Pratyamaha. मेरा कान्ना बुंगला आ रहा है Aham vandai, vandamahai, vandamahai. महोदय 10 लकारे सर्वं इदानीम् अत्याने वयं चतुर्णां लकाराणाम् एव अध्ययनं कुर्मः लट् लोट् लङ् एण्ड् विधिलिङ् अनदन्तङ्ग तेषां प्रत्ययः किञ्चित् भिन्नाः भवन्ति इदानीम् अदन्तङ्गस्य प्रत्ययः एव मया लिखितानि सन्ति अत्र परन्तु पित् प्रत्ययः तु एतादृशः एव एतानि एव एता एव प्रत्ययः यः पित् प्रत्ययः नास्ति स अपित् प्रत्ययः by default apit pratyayah अपि द्विविधा भवन्ति अजादि अपित् हलादि अपित् अत्र अजादि अपित् अन्ति अन्ते ए इथे इते हलादि अपित् ते से द्वे वहे महे starting with a hal this is starting with a swara or ach these are called apit pratyayas महोदय किञ्चित् उदाहरणम् अजादि Anti, santi, अन्ति अस्ति अन्ति अन्ति अन्ते अस्ति गच्छन्ति ताः गच्छन्ति वन्दन्ते वन्दन्ते वन्दे वन्देथे वन्देथे वन्देते vandate, vandete, vandante. हाँ वन्दते वन्देते वन्देथे वन्दन्ते इति वन्दते वन्दसे वन्दध्वे वन्दावहे वन्दामहे वन्दे वन्दामहे वन्दामहे वन्दे ऊपर अस्ति है so out of these pratyayas only 14 you have to remember. Can anyone tell me this 14 pratyayas? Try. T C Mi लङ् लकारस्य इत् इस् तु शप् So start with ajadi pit pratyayas. Ani, Ava. Tip, tip. So ajadi starting with a swara or ach. Ani, Ava, Am. Ye, Avake. I, avahai, amahai. I, Avahai, Amakai, Shap. And shap. And shap. Tisi mi, tu, it. Tu, itas. Sakara, sakar. Tu, it, is. Or tu, ta, sa. Tu, ta, sa. So, now if I ask you, Bharti Bhagini, haladi pit pratyayah vadatu. Haladi prit, kevalam. Haladi pit, apit na, haladi pit. We have to remember pit pratyayas, not apit pratyayas. Haladi pit pratyayah. षट् प्रत्ययाः सन्ति मया तु पठनं शेषः अहं पठिष्यामि अनन्तरं पठिष्यामि पुनः पुनः अस्तु सत्या भगिनी वदतु हलादि पित् प्रत्ययः इत् इस् तु आनि आवाम ति सि मि तु त स ति सि मि तु त स और इत इस whatever you want to say हलादि पित् now अजादि पित् सप्त प्रत्यय अष्ट प्रत्ययाः सन्ति अजादि पित् कः वदति का वदति पल्लवी भगिनी वक्तुं शक्नोति वा प्रयत्नं करोमि अजादि पित् आनि आव आम and आवहै आमहै
and shap, and one more is remaining. I. I, I. And I. I, avahai, amahai, and shap. And lang lakarasya pratyaya. It is easy to remember ani, ava, ama. Then the next comes easy to remember. Then I, avahai, amahai, it is easy to remember. And sep. Ani, ava, ama, I, avahai, amahai, shap. Haladipit, tisimi, tu, tasa. Sir, I have one doubt. This is you said earlier 18 into 4, 72 plus 2 you added, sir. What are those two, sir? Tat pratyaya. In the lot lakar there are two rupas in the pratham purush and madhyam purush ekvachan. Bhavatu bhavatat, gaccha gacchatat. Okay. They are called tat pratyaya, sir. Tat. Okay. Right. Okay. Got it. Generally, when it is given in the books, they would have given both the forms. See, Atra pashyadu, tu tat. Atra tu iti pit pratyaya asti, parantu tat iti pit pratyaya nasti. Where does it come, Mahodaya? Usage madhye? Bhavatu bhavatat. Oh, bhavatat can be said. Yes, yes. द्वयोः रूपयोः अर्थं भिन्नम् अस्ति पठतु पठता महोदय No. So technically speaking, for the general purpose, it is the same. Bhavatu bhavatat will be the same. If it is a request and anything, then you can use a bhavatat specifically. Want to differentiate. An order, then bhavatu. Bhavatu. The original chart tiptaschi that asti va Mahoday. This is the lakara pratyaya. Lakara pratyaya. Adant angasya ting pratyaya. Tesham thane ayam adesha. So लादेशः मैंने आपको बताया था लादेशः लकारस्य स्थाने एते आदेशाः भवन्ति. He was telling the changes happen in the changes is happening in the adesha because tiptaschi sipthastha mipvasmas it changes into ti taha anti si thaha thaha mi vahamaha. Sip, if I say tip tas केन कारणेन सकारस्य संज्ञा न भवति को वदति न विभक्तौ तु स्मः अनेन विभक्ति संज्ञकः ये प्रत्ययाः सन्ति तस्य सकारस्य मकारस्य न भवति तवर्गस्य तथा सकारस्य मकारस्य न भवति. सो अत्र तस् थस् वस् इति अस्ति तर्हि सकारस्य ससजुषोरुः अनेन ऋत्वं भवति तदनन्तरं विसर्ग भवति. ससजुषोरुः खरवसाने विसर्जनीयः तेन विसर्गः भवति अनेन तः थः वः. That's why Ramas becomes Ramah. Ramas will then becomes Ramaru. Ramaru, and then after its sangya Ramar, then Kharvasane Visarjaniya. Oh, fourth step. We'll undertake the detailed Sandhi Prakarana. It should be a part of this because when we are doing the Rupam, you need to understand both Swara Sandhi, Visarga Sandhi as well as Vyanjan Sandhi. It has to be there with the sutrams, but you all know, so I have skipped it. If you want, we can add it. Please, Mahodaya. Okay. So, you have time. We have exceeded the time, rather. So, I was planning to go through the lakar pratyayas. Can anyone read it for me, Charlie? एक बार read कर लीजिए आप.
I will read. Yeah, please do that. Mute मध्ये अस्ति भवान्. Now audible. हाँ वदतु. This lat lakarah parasmaipadi ti tah anti madhyama purusha si thah tha uttama purusha mi vahamah. Similarly, lat lakar atmanepadi te ite ante madhyama purusha se ithe dve उत्तम पुरुष ए वहे महे. उत्तमम्. इदानीं भारती भगिनी लोट् लकारस्य प्रत्ययः. लोट् लकारः परस्मैपदी प्रथम पुरुषः तु तात् द्वितीय प्रथम पुरुष एकवचने द्विवचने ताम् बहुवचने अन्तु मध्यम पुरुष एकवचने तात् द्विवचने तम तथा बहुवचने तौ उत्तम पुरुषे आनि आव आम. आम नास्ति आम. आम आम. हलन्तमकार नास्ति खलु. आम. इदानीं आत्मनेपदी वद. आत्मनेपदी प्रथम पुरुष एकवचने ताम द्विवचने इताम. न द्विवचन वक्तव्यं न वक्तव्यं. ताम इताम अन्ताम एवं. अस्तु. ताम इताम अन्ताम स्व इथाम त्वम ऐ आवहै आमहै. उत्तमम्. पुनः एकवारं कार्तिकेय महोदय एकवारं वदतु. लोट् लकारस्य. लोट् लकारस्य प्रथमपुरुषः तु तात् ताम् अन्तु मध्यमपुरुष शून्यतात् तं त. शून्यतात् तं त उत्तमपुरुष आनि आव आम आम्. आनि आम आम आनि आव आम. लोट् आत्मनेपदी प्रथमपुरुष ताम् इताम् अन्ताम् मध्यमपुरुष स्व इथाम् द्वम् उत्तमपुरुष ए उत्तमपुरुष ऐ आवहै आमहै. उत्तमम्. लङ् लकारस्य प्रत्ययः सत्या भगिनी. महोदय. ताताम् अन् स तं त अं व म. त ईताम् अन्त. ईतां नास्ति. ईतां नास्ति. त इताम् अन्त. त इताम् अन्त ताः इतां द्वम् इ वहि महि. उत्तमम्. एकवारं कोऽपि अन्य पठतु. सुजाता भगिनी लङ् लकारस्य प्रत्ययः वदतु कृपया. तो ताम् अन् स तं त अं व म परस्मैपदी. आत्मनेपदी तो इताम् अन्त थाः इथां द्वम् इ वहि महि. उत्तमम्. मैथिली भगिनी विधिलिङ् लकारस्य प्रत्ययः. विधिलिङ् इत् इताम् इहु. It first I will tell for parasmay. ठीक है. Okay. It itam ihu ihi itam ita iyam iva ima. उत्तमम्. Iyatam iran itaha ईथाः iyatham idvam iya ivahi imahi. रीटा भगिनी वदति वा. अन्वित् भवतु. विधिलिङ् लकारः परस्मैपद इत् इताम् इयुः इहि इतम् इत इयम् इव इम. आत्मनेपदी ईत् इयाताम् ईत् नास्ति. ईत इयाताम् ईरन् ईथाः इयाथाम् ईद्वम् ईय ईवहि ईमहि. अस्तु. इदानीम् अहम् एकम् अङ्गं वदामि. पठ इति अङ्गम् अस्ति. तस्य विधिलिङ् लकारस्य प्रयोगं कथं भवति वदतु.
प्रत्ययस्य योजनं कथं भवति? पठ प्लस् इत् पठेत् इति भवति। पठेत् पठेतां पठेत् पठेयुः पठेतां पठेयुः पठेयुः पठेः पठः पठेतं पठेत पठेयं पठेव पठेम। उत्तमं। गुणादेशः भवति सर्वत्र। इदानीं वन्द इति धातुः अस्ति। वन्द इति अङ्गं, तस्य विधिलकार-प्रत्ययः कथं भवति? वन्देत वन्देयातां वन्देरन् वन्देयुः वन्देयुः कथम् आगच्छति? नै आत्मनेपदी एकमेव कृत्वा वदतु। सुजाता गुजर् महोदय वदतु। वन्द इति अङ्गमस्ति, इदानीं वदतु। वन्देत वन्देयातां वन्देरन् वन्देथाः वन्देयाथां वन्देध्वं એટલે અહીંથી વિતોર કેટલું જોઈ લે. વંદે વહી વંદે મહી. મેં તો કહ્યું 4 કિલોમીટર, કારણ કે તમે શું 4 કે 5 એટલું હશે. Rita Bagini is. किं करोमि? So when we are completed with the anga formation, we can just add maybe some sutras here and there, then you have the form ready with us. Mahodaya, for Atmanepati Dhatu is in the right side, so Karmani also little bit change or same? So Karmani Pratyaya will be same, then the Yak Pratyaya will come in between, just before that. So Anga will change. Anga will not be Yak, Shap will not be there. Okay. So in place of there is a Yakara. Yakara. Vandyate, Vandyete, Vandyante. अस्तु, तर्हि वन्दते न भवति, वन्द्यते। ओके, वन्द्यते वन्द्येते वन्द्यन्ते वन्द्यसे वन्द्येथे वन्द्यध्वे वन्द्ये वन्द्यावहे वन्द्यामहे। अवगन्तुं शक्नुवन्ति वा? आं महोदय। अस्मिन् पाठितेषु अद्य पाठितेषु बिन्दुषु कोऽपि सन्देहः अस्ति वा? न महोदय। पुनः एकवारं